हरिः ओम् श्रीगुरुभ्यो नमः। हरिः ओम् पादारविन्दशतकम्। महिम्नः पन्थानम् मदनपरिपन्थिप्रणयिनी प्रभुर्निर्णेतुम् ते भवति यतमानोऽपिकतमः। तथापि श्रीकाञ्ची विहृतिरसिके कोऽपि मनसो विपाकस्त्वत्पादस्तुतिविधिषु जल्पाकयति माम्। गलग्राही पौरन्दर पुरवनी पल्लवरुचा धृतप्राथम्यानाम् अरुणमहसाम् आदिमगुरुः। समिन्धे बन्धूक स्तबकसह युद्ध्वा दिशि दिशि प्रसर्पन् कामाक्ष्याः चरणकिरणानाम् अरुणिमा। मरालीनाम् यानाभ्यसनकलनामूलगुरवे दरिद्राणाम् त्राण व्यतिकरसुरोद्यानतरवे। तमस्काण्डप्रौढे प्रकटनतिरस्कारपटवे जनोऽयम् कामाक्ष्याः चरणनलिनाय स्पृहयते। वहन्तीम् सैन्धूरीम् सरणिमवनम्रामरपुरी पुरन्ध्री सीमन्ते कविकमलबालार्कसुषमा। त्रयी सीमन्तिन्याः स्तनतटनिचोलारुणपटी विभान्ति कामाक्ष्याः पदनलिनकान्तेर्विजयते। प्रणम्रीभूतस्य प्रणयकलहत्रस्तमनसः स्मरारातेश्चूडा वियति गृहमेधीहिमकरः। ययो सान्ध्याम् कान्तिम् वहति सुषमाभिश्चरणयोः तयोर्मे कामाक्ष्या हृदयमपतन्द्रम् विहरताम्। ययोः पीठायन्ते विबुधमुकुटीनाम् पटलिका ययोः सौधायन्ते स्वयमुदयभाजो भणितयः। ययोर्दासायन्ते सरसिजभवाध्याचरणयोः तयोर्मे कामाक्ष्या दिनमनुवरीवर्तु हृदयम्। नयन्ति सङ्कोचम् सरसिजरुचम् दिक्परिसरे सृजन्ति लौहित्यम् नखकिरणचन्द्रार्धखचिता। कवीन्द्राणामृत्कैरव विकसनोद्योगजननी स्फुरन्ति कामाक्ष्याः चरणरुचिसन्ध्याभिजयते। विरावैर्माञ्जीरैः किमपि कथयन्तीव मधुरम् पुरस्तादानम्रे पुरविजयिनी स्मेरवदने। वयस्येव प्रौढा शिथिलयतिया प्रेमकलह प्ररोहम् कामाक्ष्याः चरणयुगली साभिजयते। सुपर्वस्त्रीलोला अकपरिचितम् षट्पदकुलैः स्फुरल्लाक्षारागम् तरुणतरणी ज्योतिररुणैः। भृतम् कान्त्यम्भोभिः विसृमरमरन्धैः सरसिजैः विधत्ते कामाक्ष्याः चरणयुगलम् बन्धुपदवीम्। रजः संसर्गेऽपि स्थितम् अरजसामेव हृदये परम् रक्तत्वेन स्थितमपि विरक्तैकशरणम्। अलभ्यम् मन्दानाम् ददधपि सदा मन्दगतिताम् विधत्ते कामाक्ष्याः चरणयुगमाश्चर्यलहरीम्। जटाला मञ्जीर स्फुरदरुणरत्नांशुनिकरैः निशीदन्ति मध्ये नखरुचिझरी गाङ्गपयसाम्। जगत्त्राणम् कर्तुम् मम जननि कामाक्षि नियतम् तपश्चर्याम् धत्ते तव चरणपाथोजयुगली। तुलाकोटिद्वन्द्व
क्वणितभणिता भीतिवचसोः विनम्रम् कामाक्षी विसुमरमहः पाटलितयोः क्षणम् विन्यासेन क्षपिततमसोर्मेललितयोः पुनीयान्मूर्धानम् पुरहरपुरन्ध्री चरणयोः भवानि द्रुह्येत भवनिबिडतेभ्यो मम मुहुः तमो व्यामोहेभ्यः तव जननि कामाक्षि चरणौ ययो लाक्षाबिन्धु स्फुरणधरणा धूर्जटिजटा कुटीरा शोणाङ्कम् वहति वपुरेणाङ्ककलिका पवित्रीकुर्युर्नः पदतलभुवः पाटलरुचः परागास्ते पाप प्रशमनधुरीणाः परशिवे कणम् लब्धुम् एषा निज शिरसि कामाक्षि विवशा बलन्तो व्यातन्वन् त्यहमहमिकाम् वासवमुखाः बलाकामालाभेर्नखरुचिमयीभिः परिवृते विनम्रस्वर्नारी विकचकचकालाम्बुदकुले स्फुरन्तः कामाक्षी स्फुटदलितबन्धूकसुहृदः तटिल्लेखायन्ते तव चरणपाथोजकिरणाः सरागः सद्वेषः प्रसुमरसरोजे प्रतिदिनम् निसर्गादाक्रामन् विबुधजनमूर्धानमधिकम् कथम् कारम् मातः कथय पदपद्मस्तव सताम् नतानाम् कामाक्षी प्रकटयति कैवल्यसरणिम् जपालक्ष्मी शोणो जननि परमज्ञाननलिनी विकासव्यासङ्गो विफलितजगज्जाड्यगरिमा मनः पूर्वाद्रिम् मे तिलकयतु कामाक्षितरसा तमस्काण्डद्रोही तव चरणपाथोजरमणः नमस्कुर्म प्रेङ्मुन् मणिकटकनीलोत्पलमहः पयोधौरिङ्खद्भिः नखकिरणफेनैर्दवलिते स्फुटम् कुर्वाणाय प्रबलचलदौर्वानलशिखा वितर्कम् कामाक्ष्याः सततमनुनिम्ने चरणयोः शिवे पाशायेताम् अलघुनितमकूपकुहरे दिनाधीशायेताम् मम हृदयपाथोज विपिने नभो मासायेताम् सरसकवितारीति सरिति त्वदीयौ कामाक्षी प्रसुतकिरणौ देवि चरणौ निशक्तम् श्रुत्यन्ते नयनमिव सद्वृत्तरुचिरैः समैर्जुष्टम् शुद्धैः अधरमिव रम्यैर्द्विजगणैः शिवे वक्षो जन्म द्वितयमिव मुक्ताश्रितमुमे त्वदीयम् कामाक्षी प्रणतशरणम् नौमि चरणम् नमस्या संसज्जन् नमुचि परिपन्थि प्रणयिनी निसर्गप्रेङ्खोल कुरलकुलकालाहिषबले नखच्छाया दुग्धो दधि पयसि ते वैद्रुमरुचाम् प्रचारम् कामाक्षी प्रचुरयति पादाब्जसुषमा कदा दूरीकर्तुम् कटुदुरितकाकोलजनितम् महान्तम् सन्तापम् मदनपरिपन्थि प्रियतमे क्षणात्ते कामाक्षी त्रिभुवनपरीतापहरणे पटीयाम् संलप्स्ये पदकमलसेवामृतरसम् ययो सान्ध्यम् रोचिः सततमरुणिम्ने स्पृहयते ययो चान्द्रीकान्तिः परिपतति दृष्ट्वा नखरुचिम् ययो पाकोद्रेकम् पिपठिषति भक्त्या किसलयम् मृदिम्नः कामाक्ष्या
मनसि चरणौ तौ तनुमहे जगन्नेदम् नेदम् परमिति परित्यज्य यतिभिः कुशाग्रीयस्वान्तैः कुशलधिषणैः शास्त्रसरणौ गवेष्यम् कामाक्षि ध्रुवमकृतकानाम् गिरिसुते गिरामैदम्पर्यम् तव चरणपद्मम् विजयते कृतस्नानम् शास्त्रामृतसरसि कामाक्षि नितराम् दधानम् वैशद्यम् कलितरसमानन्दसुधया अलङ्कारम् भूमेः मुनिजनमनश्चिन्मयमहा पयोधेरन्तस्थम् तव चरणरत्नम् मृगयते मनो गेहे मोहोत् भवति मिरपूर्णे मम मुहुः दरिद्राणि कुर्वन् दिनकरसहस्राणि किरणैः विधत्ताम् कामाक्षि प्रसृमरतमो वञ्चनचणः क्षणार्धम् सान्निध्यम् चरणमणिदीपो जननि ते कवीनाम् चेतोवन् नखररुचि सम्पर्कि विबुध स्रवन्ति श्रोतावत् पटुमुखरितम् हंसकरवैः दिनारम्भ श्रीवन् नियतमरुणच्छाय सुभगम् मदन्तः कामाक्ष्याः स्फुरतु पदपङ्केरुहयुगम् सदा किम् सम्पर्कात् प्रकृतिकठिनैनाकिमकुटैः तटैर्निहाराद्रैः अधिकमणुना योगि मनसा बिभिन्ते सम्मोहम् शिशिरयति भक्तानपि दृशा अदृश्यम् कामाक्षि प्रकटयति ते पादयुगलम् पवित्राभ्यामम्भ प्रकृतिमृदुलाभ्याम् तव शिवे पदाभ्याम् कामाक्षि प्रसवमभिभूतैः सचकितैः प्रवालैरम्भोजैः अपि च वनवासव्रतदशाः सदैवारभ्यन्ते परिचरितनानाद्विजगणैः चिरादृश्या हंसैः कथमपि सदा हंससुलभम् निरस्यन्ति जाड्यम् नियतजडमध्यैकशरणम् अदोषव्यासङ्गा सततमपि दोषाप्तिमलिनम् पयोजम् कामाक्ष्याः परिहसति पादाब्जयुगली सुराणामानन्द प्रबलनतया मण्डनतया नखे दुर्जोत्स्नाभिः विसृमरतमः खण्डनतया पयोजश्रीद्वेष व्रतरततया तच्चरणयोः विलासः कामाक्षि प्रकटयति नैशाकरदशाम् सितिम् न कान्तीनाम् नखरजंशाम् पादनलिन छवीनाम् शोणिम्न तव जननि कामाक्षि नमने लभन्ते मन्दार घ्रदितनव बन्धूककुसुम स्रजाम् सामीचीन्यम् सुरपुरपुरन्ध्रीकचभराः स्फुरन्मध्ये शुद्धे नख किरणदुग्धाब्धिपयसाम् वहन्नब्जम् चक्रम् दरमपि च लेखात्मकतया श्रितो मात्स्यम् रूपम् श्रियमपि दधानो निरुपमाम् त्रिधामा कामाक्ष्याः पदनलिननामा विजयते नखश्रीसन्नद्धस्तबकनिचितः स्वैश्च किरणैः पिशङ्घैः कामाक्षि प्रकटितलसत्पल्लवरुचिः सताम् गम्यः शङ्खे सकलफलदाता सुरतरुः त्वदीयः पादोऽयम् तुहिनगिरिराजन्यतनये वषट्कुर्वन्माञ्जी रजकलकलै कर्मलहरी हविंषि प्रोदण्डम् ज्वलित परमज्ञानदहने
महीयान् कामाक्षि स्फुटमहसि जोहोति सुधियाम् मनोवेद्या मातः तव चरणयज्वा गिरिसुते महामन्त्रम् किञ्चिन् मणिकटकनादैर्मृदु जपन् क्षिपन् दिक्षु स्वच्छम् नखरुचिमयम् भास्मनरजः नतानाम् कामाक्षि प्रकृतिपटुरुच्चाट्य ममता पिशाचीम् पादोऽयम् प्रकटयति ते मान्त्रिकदशाम् उदीते बोधेन्दौ तमसि नितराम् जग्मुषि दशाम् दरिद्राम् कामाक्षि प्रकटमनुरागम् विदधति सितेनाच्छाद्याङ्गम् नखरुचिपटेनाङ्घ्रियुगली पुरन्ध्री ते मातः स्वयमभिसरत्येव हृदयम् दिनारम्भः सम्पन् नलिन विपिनानाम् अभिनवो विकासो वासन्तः सुखविपिकलोकस्य नियतः प्रदोषः कामाक्षि प्रकट परमज्ञानशशिनः चकास्ति त्वत्पाद स्मरण महिमा शैलतनये धृतच्छायम् नित्यम् सरसिरुहमैत्री परिचितम् निधानम् दीप्तीनाम् निखिल जगताम् बोधजनकम् मुमुक्षूणाम् मार्ग प्रथनपटु कामाक्षि पदवीम् पदम् ते पातङ्गीम् परिकलयते पर्वतसुते शनैस्तीर्त्वा मोहाम् बुद्धिमतसमारोढुमनसः क्रमात् कैवल्याख्याम् सुकृति सुलभाम् सौधवलभीम् लभन्ते निःश्रेणीमिव झटिति कामाक्षि चरणम् पुरश्चर्याभिस्ते पुरमथन सीमन्ति निजनाः प्रचण्डातिक्षोभ प्रमथनकृते प्रातिभसरित् प्रवाह प्रोदण्डी कर्णजलदाय प्रणमता प्रदीपाय प्रौढे भवतमसि कामाक्षि चरण प्रसादोन्मुख्याय स्पृहयति जनोऽयम् जननि ते मरुद्भिः संसेव्या सततमपि चाञ्चल्यरहिता सदारुण्यम् यान्ति परिणति दरिद्राण सुषमा गुणोत्कर्षान्मञ्जीरजकलकलैतज्जनपटुः प्रवालम् कामाक्ष्याः परिहसति पादाब्जयुगली जगद्रक्षा दक्षा जलजरुचि शिक्षा पटुतरा सुरैर्नम्या रम्या सततमभिगम्या बुधजनैः द्वयी लीलालोला श्रुतिषु सुरपालादिमुकुटी तटी सीमाधामा तव जननि कामाक्षि पदयोः गिराम् दूरौ चोरौ जडिमतिमिराणाम् कृतजगत् परित्राणौ शोणौ मुनिहृदयलीलैकनिपुणौ नखै स्मेरौ सारौ निगमवचसाम् खण्डितभव ग्रहोन्मादौ पादौ तव जननि कामाक्षि कलये अविश्रान्तम् पङ्कम् यदपि कलयन् यावकमयम् निरस्यन् कामाक्षि प्रणमनजुषाम् पङ्कमखिलम् तुला कोटिद्वन्द्वम् दददपि च गच्छन्न तुलताम् गिरा मार्गम् पादो गिरिवरसुते लङ्घयति ते प्रवालम् संव्रीडम् विपिन विवरे वेपयति या स्फुरल्लीलम् बाला तपमधिकबालम् ददति या रुचिम् सान्ध्याम् वन्ध्याम् विरचयति या वर्धयतु सा शिवम् मे कामाक्ष्याः पदनलिनपाटल्यलहरी
किरञ्जोत्स्नारीतिम् नखमुखरुचा हंसमनसा वितन्वानप्रीतिम् विकचदरुणाम्भोरुहरुचिः प्रकाशः श्रीपादः तव जननि कामाक्षि तनुते शरत्कालप्रौढिम् शशिशकलचूडप्रियतमे नखाङ्कूरस्मेर द्युतिवितति गङ्गाम्भसि सुखम् कृतस्नानम् ज्ञानामृतममलमास्वाद्य नियतम् उदञ्चन्माञ्जीर स्फुरणमणिदीपे मम मनोज्ञे कामाक्ष्याः चरणमणिहर्मे विहरताम् भवाम् बोधौ नौकाम् जडिमविपिने पावकशिखा अमर्त्येन्द्रादीनाम् अधिमुकुटमुत्तंसकलिकाम् जगत्तापज्योत्स्नाम् अकृतकवचः पञ्जरपुटे शुकस्त्रीम् कामाक्ष्याः मनसि कलये पादयुगली परात्मप्राकाश्य प्रतिफलनचुञ्चुः प्रणमताम् मनोज्ञत्वत्पादो मणिमुकुरमुद्राम् कलयते यदीयाम् कामाक्षि प्रकृतिमसृणा शोधकदशा विधातुम् चेष्टन्ते वलरिपुवधूटीकचभराः अविश्रान्तम् तिष्ठन् अकृतकवचः कन्दरपुटी कुटीरान्तप्रौढम् नखरुचिसटालीम् प्रकटयन् प्रचण्डम् खण्डत्वम् नयतु मम कामाक्षितरसा तमो वेतण्डेन्द्रम् तव चरणकण्ठीरवपतिः पुरस्तात् कामाक्षी प्रचुररसमाखण्डलपुरी पुरन्ध्रीणाम् लास्यम् तव ललितमालोक्य शनकैः नखश्रीभिः स्मेरा बहुवितनुते नूपुररवैः चमत्कृत्याशङ्के चरणयुगले चाटुरचनाः सरोजम् निन्दन्ति नखकिरणकर्पूरशिशिरा निषिक्ता मारारेः मुकुटशशिरेखा हिमजलैः स्फुरन्ति कामाक्षि स्फुटरुचिमये पल्लवचहे तवाधत्ते मैत्री पथिकसुदृशा पादयुगली नतानाम् सम्पत्तेः अनवरतमाकर्षणजपः प्ररोहत्संसार प्रसरगरिमस्तम्भनजपः त्वदीयः कामाक्षि स्मरहरमनो मोहनजपः पटीयानः पायात् पदनलिनमञ्जीरनिनदः वितन्वीथानाथे मम शिरसि कामाक्षि कृपया पदाम्भोजन्यासम् पशुपरिभृढप्राणदयिते पिबन्तो यन्मुद्राम् प्रकटमुपकम्पापरिसरम् दृशानानान्द्यन्ते नलिनभवनारायणमुखाः प्रणामोद्यद्बृन्दारक मुकुटमन्दारकलिका विलोलल्लोलम्ब प्रकरमय धूम प्रचुरिमा प्रदीप्तः पादाब्ज द्युतिवितति पाटल्यलहरी कृशानुः कामाक्ष्या मम दहतु संसार विपिनम् वलक्षक्षीऋक्षाधिप शिशुसदृक्षैतव नखैः जिघृक्षुर्दक्षत्वम् सरसिरुह भिक्षुत्वकरणे क्षणाम्ने कामाक्षि क्षपित भव संक्षोभगरिमा वचो वैचक्षण्यम् चरणयुगली पक्ष्मलयतात् समन्तात् कामाक्षि
शततिमिरसन्तानसुभगान् अनन्ताभिर्भाभिः दिनमनुदिगन्तान् विरचयन् अहन्तायाहन्ता मम जडिमदन्तावलहरिः विभिन्ताम् सन्तापम् तव चरणचिन्तामणिरसौ दधानो भास्वत्ताम् अमृतनिलयो लोहितवपुः विनम्राणाम् सौम्यो गुरुरपि कवित्वम् च कलयन् गतो मन्दो गङ्गाधर महिषि कामाक्षि भजताम् तमः केतुर्मातः तव चरणपद्मो विजयते नयन्तीम् दासत्वम् नलिनभवमुख्यान्न सुलभ प्रदानात् दीनानाम् अमरतरुदौर्भाग्यजननी जगज्जन्मक्षेम क्षयविधुषु कामाक्षि पदयोः धुरीणामीष्टे कस्तव भणितुमाहो पुरुषिकाम् जनोऽयम् सन्तप्तः जननि भवचण्डांशु किरणैः अलब्ध्वैकम् शीतम् कणमपि परज्ञानपयसः तमो मार्गे पान्थः तव झटिति कामाक्षि शिशिराम् पदाम्भोजच्छायाम् परमशिवजाये मृगयते जगत्यम्ब श्रीमन् नखकिरणचीनाम् शुकमयम् वितानम् बिभ्राणे सुरमुकुटसङ्घट्टमसृणे निजारुण्यक्षौमाः करणवति कामाक्षि सुलभा बुधैः संविन्नारी तव चरणमाणिक्यभवने प्रतीमः कामाक्षि स्फुरिततरुणादित्यकिरण श्रियो मूलद्रव्यम् तव चरणमद्रीन्द्रतनये सुरेन्द्राशामा पूरयति यदसौ ध्वान्तमखिलम् धुनीते दिग्भागान् अपि च महसा पाटलयते महाभाष्यव्याख्या पटुशयनमारोपयति वा स्मरव्यापारेर्ष्या कृष्णनिटिलम् कारयति वा विरेफाणामध्या सयति सततम् बाधिवसतिम् प्रणम्रान् कामाक्ष्याः पदनलिनमाहात्म्यगरिमा विवेकाम्भस्रोतः स्नपनपरिपाटी शिशिरिते समीभूते शास्त्र स्मरणहलसङ्कर्षणवशा सताम् चेतक्षेत्रे वपदि तव कामाक्षि चरणौ महासंवित्सस्य प्रकरवरबीजानि गिरिसुतेः दधानो मन्दारस्तबकपरिपाटीम् नखरुचा वहन् दीप्ताशोणा गुलिभिरपि चाम्पेयकलिकाम् अशोकोल्लासम् न प्रचुरयतु कामाक्षि चरणो विकासी वासन्तः समय इव ते शर्वदयिते नखांशु प्राचुर्य प्रसृमरमरालालिधवलः स्फुरन्मञ्जीरोद्यन् मरकतमः शैवलयुतः भवत्या कामाक्षि स्फुटचरणपाटल्यकपटः नदशोणाभिख्यो नगपतितनूजे विजयते धुनानम् पङ्कौघम् परमसुलभम् कण्टककुलैः विकासव्यासङ्गम् विदधदपराधीनमनिशम् न केदुञ्जोत्स्नाभिः विशदरुचि कामाक्षिनितरा असामान्यम् मन्ये सरसिजमिदम् ते पदयुगम् करीन्द्राय द्रुह्यत् अलसगति नीलासु विमलैः पयोजैर्मात्सर्यम् प्रकटयति कामम् कलयते पदाम्भोजद्वन्द्वम् तव तदपि कामाक्षि हृदयम् मुनीनाम् शान्तानाम्
कथमनिशमस्मै स्पृहयते निरस्ता शोणिम्ना चरणकिरणानां तव शिवे समिन्धाना सन्ध्या रुचिरचलराजन्यतनये असामर्थ्यादेनं परिभवितुमेतत्समरुचां सरोजानां जाने मुकुलयति शोभां प्रतिदिनम् उपादिक्षद्दाक्ष्यं तव चरणनामा गुरुरसौ मरालानां शङ्के मसृणगतिलालित्यसरणौ अतस्ते निस्तन्द्रं नियतममुना सख्यपदवीं प्रपन्नं पाथोजं प्रतिदधति कामाक्षि कुतुकम् दधानै संसर्गं प्रकृतिमलिनै षट्पदकुलैः द्विजाधीशश्लाघा विधिषु विदधद्भिर्मुकुलता रजो मिश्रै पद्मैः नियतमपि कामाक्षिपदयोः विरोधस्ते युक्तो विषमशरवैरिप्रियतमे कवित्वश्रीमिश्री करणनिपुणौ रक्षणचणौ विपन्नानां श्रीमन् नलिनमसृणौ शोणकिरणौ मुनीन्द्राणामन्तः करणशरणौ मन्दसरणौ मनोज्ञौ कामाक्ष्या दुरितहरणौ नौमि चरणौ परस्मात् सर्वस्मात् अपि च परयो मुक्तिकरयोः नखश्रीभिर्ज्योत्स्ना कुलिततुलयो ताम्रतलयोः निलीये कामाक्ष्या निगमनुतयोर्नाकिनतयोः निरस्तप्रोन्मीलन् नलिनमदयोरेव पदयोः स्वभावादन्योन्यम् किसलयमत्पीदम् तव पदम् मृदिम्ना शोणिम्ना भगवति दधाते सदृशताम् वने पूर्वस्येच्छा सततमवने किं तु जगताम् परस्येथं भेदः स्फुरति हृदि कामाक्षि सुधियाम् कथं वाचालोऽपि प्रकटमणिमञ्जीरनिनदैः सदैवानन्दार्द्रान् विरचयति वाचं यमजनान् प्रकृत्या ते शोणः छविरपि च कामाक्षि चरणो मनीषा नैर्मल्यम् कथमिव नृणां मांसलयते चलतृष्णावीची परिचलनपर्याकुलतया मुहुर्भ्रान्तस्तान्तः परमशिव वामाक्षि परवान् तितीर्षु कामाक्षि प्रचुरतरकर्माम्बुधिममुम् कदाहं लप्स्येते चरणमणिसेतुं गिरिसुते विशुष्यन्त्यां प्रज्ञा सरिति दुरितग्रीष्मसमय प्रभावेण क्षीणे सति मम मनः केकिनिषुचा त्वदीयः कामाक्षि स्फुरितचरणाम्भोधमहिमा नभो मासाटोपम् नगपतिसुते किं न कुरुते विनम्राणां चेतो भवनवलभी सीम्निचरण प्रदीपे प्राकाश्यम् ददति तव निर्धूततमसि असीमा कामाक्षि स्वयमलघुदुष्कर्मलहरी विघूर्णन्ति शान्तिं शलभपरिपाटीव भजते विराजन्ति शुक्तिः नखकिरणमुक्तामणिततेः विपत्पाथोराशौ तरिरपि नराणां प्रणमता त्वदीयः कामाक्षि ध्रुवमलघुवह्निर्भववने मुनीनां ज्ञानाग्नेः अरणिरयमङ्घ्रेर्विजयते समस्तैः संसेव्यः सततमपि कामाक्षि विबुधैः स्तुतो गन्धर्वस्त्री सुललितविपञ्ची कलरवैः भवत्या भिन्दानु
भवगिरिकुलम् जृम्भिततमो बलद्रोही मातः चरणपुरुहूतो विजयते वसन्तम् भक्तानाम् अपि मनसि नित्यम् परिलसत् घनच्छायापूर्णम् शुचिमपि नृणाम् तापशमनम् न खेदुञ्जोत्स्नाभिः शिशिरमपि पद्मोदयकरम् नमामः कामाक्ष्याः चरणमधिकाश्चर्यकरणम् कवीन्द्राणाम् नानाभणितिगुणचित्रीकृतवचः प्रपञ्चव्यापार प्रकटनकला कौशलनिधिः अधः कुर्वन्नब्जम् सनकभृगुमुख्यैर्मुनिजनैः नमस्य कामाक्ष्याः चरणपरमेष्टि विजयते भवत्या कामाक्षि स्फुरितपदपङ्केरुहभुवा परागाणाम् पूरैः परिहृतकलङ्कव्यतिकरैः नतानामामृष्टे हृदयमुकुरे निर्मलरुचि प्रसन्ने निःशेषम् प्रतिफलति विश्वम् गिरिसुते तवत्रस्तम् पादात् किसलयमरण्यान्तरमगात् परम् रेखारूपम् कमलममुमेवाश्रितमभूत् जितानाम् कामाक्षि द्वितयमपि युक्तम् परिभवे विदेशे वासो वा शरणगमनम् वा निजरिपोः गृहीत्वा याथार्थ्यम् निगमवचसाम् देशिककृपा कटाक्षर्कज्योतिः शमितममता बन्धतमसः यतन्ते कामाक्षि प्रतिदिवसमन्तर्द्रढयितुम् त्वदीयम् पादाब्जम् सुकृतपरिपाकेन सुजनाः जडानामप्यम्ब स्मरणसमये त्वच्छरणयोः भ्रमन्मन्थक्ष्माभृ घुमुघुमितसिन्धुप्रतिभटाः प्रसन्ना कामाक्षि प्रसवमधरस्पन्दनकलाः भवन्ति स्वच्छन्दम् प्रकृतिपरिपक्वा भणितयः वहन्नप्यश्रान्तम् मधुरनिनदम् हंसकमसौ तमेवाधः कर्तुम् किमिव यतते केलिगमने भवस्यैवानन्दम् विदधदपि कामाक्षि चरणो भवत्यास्तद्रोहम् भगवति किमेवम् वितनुते यदत्यन्तम् ताम्यत् अलसगति वार्ता स्वपि शिवे तदेतत् कामाक्षि प्रकृतिमृदुलम् ते पदयुगम् किरीटै सङ्घट्टम् कथमिव सुरौघस्य सहते मुनीन्द्राणामास्ते मनसि च कथम् सूचिनिशिते मनोरङ्गे मत्के विबुधजनसम्मोदजननी सरागव्यासङ्गम् सरसमृदुसञ्चारसुभगा मनोज्ञा कामाक्षि प्रकटयतु लास्य प्रकरणम् रणन्मञ्जीराते चरणयुगळीनर्तकवधूः परिष्कुर्वन्मातः पशुपतिकपर्दम् च विषये पराचामृत्पद्मम् परमभणितीनाम् च मकुटम् भवाख्ये पाथोधौ परिहरतु कामाक्षि ममता पराधीनत्वम् मे परिमुषितपाथोजमहिमा प्रसूनै सम्पर्कात् अमरतरुणी कुन्तलभवैः अभीष्टानाम् दानात् अनिशमपि कामाक्षि नमताम् स्वसङ्गात् कङ्केणी प्रसवजनकत्वेन च शिवे त्रिधा धत्ते वार्ताम् सुरभिरिति पादो गिरिसुते
महामोहस्तेन व्यतिकरभयात् पालयति यो विनिक्षिप्तः स्वस्मिन् मुनिजनमनोरत्नमनिशम् सरागस्योद्रेकात् सततमपि कामाक्षितरसा किमेवं पादोऽसौ किसलयरुचिं चोरयति ते सदा स्वादुङ्कारं विषयलहरी शालिकणिका समास्वाद्य श्रान्तं हृदयशुकपोतं जननि मे कृपाजाले फाले क्षणमहिषि कामाक्षिरभसात् गृहीत्वा रुन्धिताः तव पदयुगी पञ्जरपुटे धुनानं कामाक्षि स्मरणलवमात्रेण जडिमा ज्वरप्रौढिं गूढ स्थितिनिगमनैकुञ्जकुहरे अलभ्यं सर्वेषां कतिचन लभन्ते सुकृतिनः चिरादन्विष्यन्तः तव चरणसिद्धौषधमिदम् रणन्मञ्जीराभ्यां ललितगमनाभ्यां सुकृतिनां मनोवास्तव्याभ्यां मतिततिमिराभ्यां न खलु च निधेयाभ्यां पत्या निज शिरसि कामाक्षि सततं नमस्ते पादाभ्यां नलिन मृदुलाभ्यां गिरिसुते सुरागे राकेन्दु प्रतिनिधिमुखे पर्वतसुते चिरालभ्ये भक्त्या शमधनजनानां परिषदा मनोभृङ्गो मक्तः पदकमलयुग्मे जननिते प्रकामं कामाक्षी त्रिपुरहरवामाक्षि रमताम् शिवे संवित्पाशैः शशिशकलचूडप्रियतमे शनैर्गत्या गत्या जितमदगजेन्द्रे गिरिसुते यतन्ते सन्तस्ते जननि चरणालानयुगले सदा बद्धुं चित्त प्रमदकरियूथं दृढतरम् यशस्सूते मातः मधुरकवितां पक्ष्मलयते श्रियं दत्ते चित्ते कमपि परिपाकं प्रथयते सतां पाशग्रन्थिं शिथिलयति ते किं न कुरुते प्रपन्ने कामाक्ष्याः प्रणति परिपाटी चरणयोः मनीषा माहेन्द्रीं ककुभिव सदां कामपि दशां प्रधत्ते कामाक्ष्याः चरणतरुणादित्यकिरणः यदीये सम्पर्के धृतरसमरन्धा कवयतां परिपाकं धत्ते परिमलवती सूक्तिनलिनी पुरमारारातिः पुरमजयदम्बस्तव शतैः प्रसन्नायां यस्य त्वयि तुहिन शैलेन्द्रतनये पदं तत्कामाक्षि स्फुरतु तरसा कालसमये समायाते मातः मम मनसि पादाब्जयुगनी पदद्वन्द्वं मन्दं गतिषु निवसन्तं हृदि सतां गिरामन्ते भ्रान्तं कृतकरहितानां परिबृढे जनानामानन्दं जननि जनयन्तं प्रणमतां त्वदीयं कामाक्षी प्रतिदिनमहं नौमि विमलम् इदं यः कामाक्ष्याः चरणनलिनस्तोत्रशतकम् जपे नित्यं भक्त्या निखिल जगदाह्लादजनकम् स विश्वेषां वन्द्यः सकलकविलोकैकतिलकः चिरं भुक्त्वा भोगन् परिणमति चिद्रूपकलया इति श्रीमूककविसार्वभौमकृतौ पञ्चशत्यां पादारविन्दशतकं सम्पूर्णम्।